यत्पदाम्भोरुहध्यानविद्धस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यावुनेयं नमामि तम्। अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्भगवद्गीताभाष्ये द्वितीयः अध्यायः, तत्र त्रयोदशः श्लोकः। देहिनोऽस्मिन् यथा देहे कौमारं यौवनञ्जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति इति त्रयोदशश्लोकः अभूत्। चतुर्दशः श्लोकः, मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तान् तितिक्षस्व भारत। पुनः पूर्वोक्तमेव अर्थतत्त्वं विवृणोति। हे भारत, हे कौन्तेय, शीतोष्णसुखदुःखदाः मात्रास्पर्शाः इमाः इमे आगमापायिनः अनित्याः, अतः भारत त्वं तितिक्षस्व, त्वं तितिक्षस्व इति चेत् तितिक्षया सहस्व इत्यर्थः, परमया सहनया बुद्ध्या अस्य सहनं कुरुष्व, कथमपि एतत् अनिवार्यरूपेण प्राप्यमानं, अतः महता शान्त्या परमया शान्त्या एतत् अनुभोक्तव्यमेव। किमर्थमिति चेत् एताः अनित्याः आगमापायिनः, आगमः इति चेत् आयाति इत्यर्थः उत्पत्तिः, अपायः इति चेत् नाशः, आगम अपायिनः उत्पत्तिविनाशशालिनः, उत्पत्तिविनाशशालित्वात् अनित्याः के एते मात्रास्पर्शाः शीतोष्णसुखदुःखदाः। मात्रास्पर्शाः इन्द्रियादीनाम्, अस्माकम् इन्द्रियादीनां संयोगेनैव, स्पर्शेनैव, संयोगेनैव उत्पद्यमानाः के शैत्यम् औष्ण्यं सुखं दुःखम् इत्येवं रूपेण विद्यमानं द्वन्द्वम् इत्यर्थः। शीतोष्णरूपं सुखदुःखादिरूपञ्च द्वन्द्वम् आगमापायी उत्पत्तिविनाशशाली अनित्यम् आयाति गच्छति, तत्तु
ಸೋಢವ್ಯಮೇವ. ಸೋಢವ್ಯಂ ತಿತಿಕ್ಷ್ಯಂ ಇತ್ಯರ್ಥ. ಅನಿವಾರ್ಯ ರೂಪೇಣ ತತ್ ಅನುಭಾವ್ಯಮೇವ. ಸುಖ ದುಃಖಾದಿಕಂ ವಿನಾ ಕಿಮಪಿ ಜೀವನಂ ಯಸ್ಯ ಕಸ್ಯಾಪಿ ಅಭೂತ್ ಇತಿ ಕುತ್ರಾಪಿ ಕಸ್ಮಾಚಿದಪಿ ಶ್ರೂಯತೆ ವಾ ನ ಭವಿತುಮೇವ ಅರ್ಹತಿ. ಅತಃ ತತ್ ಏಕಂ ಅನಿವಾರ್ಯಂ ಅಂಗಂ. ತದೇವ ಅತ್ರ ಭಾಷ್ಯೇ ವ್ಯಾಖ್ಯಾನಂ ಕುರುವಂತಿ. ಶಬ್ದ ಸ್ಪರ್ಶ ರೂಪ ಸರಸಗಂಧಾಃ ಸಾಶ್ರಯಃ ತನ್ಮಾತ್ರ ಕಾರ್ಯತ್ವಾತ್ ಮಾತ್ರ ಇತ್ಯುಚ್ಯಂತೆ. ಶಬ್ದಃ ಶಬ್ದ ತನ್ಮಾತ್ರಾತ್ ಸ್ಪರ್ಶಃ ತನ್ ಸ್ಪರ್ಶ ತನ್ಮಾತ್ರಾತ್ ರೂಪಂ ರೂಪ ತನ್ಮಾತ್ರಾತ್ ರಸಃ ರಸ ತನ್ಮಾತ್ರಾತ್ ಗಂಧಃ ಗಂಧ ತನ್ಮಾತ್ರಾಚ್ಚ ಉತ್ಪದ್ಯತೆ. ಅತಃ ಮಾತ್ರ ಕಾರ್ಯಃ ಶೀತೋಷ್ಣ ರೂಪರಸಗಂಧಸ್ಪರ್ಶಃ ಮಾತ್ರಕಾರ್ಯರೂಪೇಣ ವಿದ್ಯಮಾನಾಃ ರೂಪರಸಗಂಧಸ್ಪರ್ಶಃ ತೇಯೇವ ಮಾತ್ರಸ್ಪರ್ಶಃ ಇತ್ಯುಚ್ಯಂತೆ. ಮಾತ್ರಯಾ ಸಹ ವಿದ್ಯಮಾನಾಃ ಶೀತೋಷ್ಣ ಸುಖ ದುಃಖ ರೂಪರಸಗಂಧಸ್ಪರ್ಶಃ ಇತ್ಯರ್ಥ. ತನ್ಮಾತ್ರ ಸಹಿತ ರೂಪರಸಾದಯಃ ತದೇವ ಸಾಶ್ರಯಃ. ಗಂಧಸ್ಯ ಆಶ್ರಯಃ ಗಂಧತನ್ಮಾತ್ರಂ, ರಸಸ್ಯ ಆಶ್ರಯಃ ರಸತನ್ಮಾತ್ರಂ, ಶಬ್ದಸ್ಯ ಆಶ್ರಯಃ ಶಬ್ದತನ್ಮಾತ್ರಂ. ಅತಃ ಆಶ್ರಯ ಸಹಿತಾಃ ಇಮೇ ಪಂಚ. ತನ್ಮಾತ್ರ ಸಹಿತಾಃ ಶಬ್ದ ಸ್ಪರ್ಶ ರೂಪ ರಸಗಂಧಃ ಇತ್ಯರ್ಥ. ತನ್ಮಾತ್ರ ಸಹಿತಾಃ ಶಬ್ದ ಸ್ಪರ್ಶ ರೂಪ ರಸಗಂಧಃ ಏವ ಕೇವಲಂ ಮಾತ್ರ ಶಬ್ದೇನಾಪಿ ಉಚ್ಯಂತೆ. ಕಿಮರ್ಥಮಿತಿ ಚೇತ್ ಮಾತ್ರಾತಃ ಏವ ಇಮೇ ಉತ್ಪದ್ಯಂತೆ. ನಾಮ ಮಾತ್ರ ಕಾರ್ಯಭೂತಃ. ಮಾತ್ರ ಕಾರ್ಯತ್ವಾತ್ ಕಾರ್ಯೇ ಕಾರಣೋಪಚಾರ ತನ್ಮಾತ್ರಾಃ. ಶ್ರೋತ್ರಾದಿಭಿಃ ತೇಷಾಂ ಸ್ಪರ್ಶಃ. ಶ್ರೋತ್ರಾದಿ ಇಂದ್ರಿಯೈಃ ತೇಷಾಂ ಶಬ್ದಸ್ಪರ್ಶಾದೀನಾಂ ಸ್ಪರ್ಶಃ. ಶ್ರೋತ್ರೇಣ ಶಬ್ದಸ್ಯ ತ್ವಗಿಂದ್ರಿಯೇಣ ಸ್ಪರ್ಶಸ್ಯ ರಸನೇಂದ್ರಿಯೇಣ ರಸಸ್ಯ ಶ್ರೋತ್ರೇಂದ್ರಿಯಂ ಘ್ರಾಣೇಂದ್ರಿಯೇಣ ಗಂಧಸ್ಯ ಏವಂ ಚಕ್ಷುರಿಂದ್ರಿಯೇಣ ರೂಪಸ್ಯ ಇತಿ ತೇಷಾಂ ಸ್ಪರ್ಶಃ. ತೇನೈವ ಶೈತ್ಯಂ ಔಷ್ಣ್ಯಂ ಮೃದು ಕಠಿಣಂ ಸುಖಂ ದುಃಖಂ ಇತ್ಯಾದಿ ರೂಪೇಣ ದ್ವಂದ್ವಾದಿಕಂ ಉತ್ಪದ್ಯಂತೆ. ಕಾವದತಿ ಶೀತೋಷ್ಣ ಸುಖ ದುಃಖದಃ ಮಾತ್ರ ಸ್ಪರ್ಶಃ ಇತಿ. ಮಾತ್ರಾಣಾಂ ಏತೇಷಾಂ ಏತಾಸಾಂ ಸ್ಪರ್ಶೇನ ಸಂಬಂಧೇನ ಸಮುದ್ಭವಂತಿ ಇತ್ಯರ್ಥ. ಸಮುತ್ಪದ್ಯ ತತ್ ಸಂಬಂಧೇನ ಸುಖ ದುಃಖ ರೂಪೇಣ ಮೃದು ಕಠಿಣ ರೂಪೇಣ ಏವಮೇವ ಸುಖ ದುಃಖ ರೂಪೇಣ ಚ ಭವತಿ. ಅತಃ ಶೀತೋಷ್ಣ ಶಬ್ದಃ ಪ್ರದರ್ಶನಾರ್ಥಃ. ಕೇವಲಂ ಶೀತೋಷ್ಣ ಇತ್ಯುಕ್ತಂ ಖಲು ಶೀತೋಷ್ಣಂ ಮೃದುಪರುಷಂ ಸುಖ ದುಃಖಂ ಏತತ್ ಸರ್ವಂ ದ್ವಂದ್ವಾದಿಕಂ ಗ್ರಾಹ್ಯಂ ಇತಿ. ಅತಃ ಯತ್ರ ಮೃದುತಾ ವರ್ತತೆ ತತ್ರ ಕಠಿಣತಾಪಿ ಭವತಿ. ಯತ್ರ ಸುಖಂ ವರ್ತತೆ ತತ್ರ ದುಃಖಮಪಿ ಭವೇದೇವ. ಯತ್ರ ಚ
औष्ण्य सुखम तत्र शैत्य दुःखम अपि भवति। यत्र च शैत्य सुखम तत्र औष्ण्य दुःखम अपि भवति। एवं एतत् सर्वम् अपि क्रमशः यद् यत् द्वन्द्वादिकं स्वजीवने भवति तत् सोढव्यं। कथं सोढव्यं? धैर्येण सोढव्यम्। अतः तितिक्षस्व इति वदति। हे भारत, त्वं तु भरतवंशीयः, भरतवंशीयः क्षत्रवंशीयः भूत्वा त्वया तु एतादृशविषये यत् मृदुस्वभावः सुखस्वभावः एव न कदापि दर्शनीयः, त्वया तु एतत् सर्वं तु सोढव्यमेव। अतः तान् तितिक्षस्व, एते तु आगमापायिनः, उत्पत्तिविनाशशीलाः। उत्पत्तिः विनाशश्च एतेषां द्वन्द्वानां स्वभावः इत्युपवर्णयति। तान् धैर्येण यावद्युद्धादिशास्त्रीयकर्मसमाप्ति, यावत् कार्यसमाप्ति सोढव्यम्, अनन्तरं तत्र सोढव्यस्य तिति धैर्येण सोढव्यम् इत्येवं रूपेण कथनस्य आवश्यकता नास्ति। अनन्तरं सुखादिकमेव, अनन्तरम् आनन्दः एव। अतः यावद्युद्धसमाप्ति त्वया एतत् सर्वं तु सोढव्यमेव। युद्धसमाप्तिं तितिक्षस्व, ते किमर्थम्? आगमापायित्वात्, ते च आगमापायित्वात् धैर्यवतां क्षन्तुं योग्याः। एते धैर्यवतः, धैर्यं धिया बुद्ध्या ये परं रमन्ते आनन्देन भवन्ति, तेषां कृते तु एतत् पूर्णरूपेण एते क्षन्तुं योग्याः भवन्ति। कुतः? सोढुं योग्याः भवन्ति, यतः इमे अनित्याः आगमापायिनः। अनित्याश्च एते ह्येते बन्धहेतुभूतकर्मनाशे सति आगमापायित्वेन अपि निवर्तन्ते इत्यर्थः। बन्धहेतुभूतकर्मनाशे सति अस्मद्बन्धः, भवबन्धः, संसारबन्धः, तदर्थम् इमे कारणभूताः। अतः एते अस्माकं कर्मनाशे सति, प्रारब्धकर्मादिनाशे सति एते सर्वेपि निवर्तन्ते। यतो हि अपायिनः, अनित्याः, नाशमपि प्राप्नुवन्ति, नाशस्वभावाः अपि इत्यर्थः। तत् क्षान्तिः किमर्था इति कदाचित् सन्देहः उदीयात्। तान् तितिक्षत्वा तितिक्षस्व इत्युक्तं, तर्हि तत् क्षान्तिः एतेषां सहनं किमर्थं कर्तव्यम् इति कदाचित् पुनः त्वयि सन्देहः समुत्पन्नः स्यात्, अथवा समुद्भूयमानः स्यात्। तदर्थं पुनः वक्ति अत्र इयं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभा। समदुःखसुखं धीरं सोमृतत्वाय कल्पते। यं हि न व्यथयन्त्येते, हे अर्जुन, पुरुषर्षभ अर्जुन, पुरुषाणां मध्ये ऋषभसदृशः श्रेष्ठः इत्यर्थः। हे पुरुषश्रेष्ठ अर्जुन, यं हि
येते नव्यथयन्ति। सुखम एवञ्च दुःखम् एतदुभयमपि समानम्। यतो हि दुःखं विना सुखं न भवति। सुखं तु दुःख असंस्पृष्टं कदापि न भवति। अतः इदे समदुःखसुखं धीरं अमृतत्वाय कल्पते, व्यथितं न करोति। कं पुरुषं धीरं येते न व्यथयन्ति। कीदृशं धीरं पुरुषं धीरं योऽयं पुरुषः समदुःखसुखम् इति मनुते सः। अतः वक्ति समदुःखसुखं धीरं पुरुषं येते न व्यथयन्ति। यं पुरुषं येते न व्यथयन्ति सः अमृतत्वाय कल्पते इति हे पुरुषऋषभ इति सम्बोध्य अर्जुनम् उपदिशति। हे अर्जुन, यं पुरुषं धीरं धैर्ययुतं, धैर्यं धीप्रधानं बुद्धिप्रधानं, बुद्ध्या एव विचार्य विश्लेषणादिकं विधाय स्पष्टरूपेण ज्ञात्वा अग्रे सरति। अतः सः धीरः धैर्ययुक्तः। सः पूर्वमेव बुद्ध्या स्पष्टरूपेण विजानाति दुःखं सुखम् उभयमपि समानम् इति। धीरः एव धैर्ययुक्तः एव सुखदुःखे समे कृत्वा गन्तुमर्हति, लाभालाभौ समे कृत्वा अग्रे सरति। धैर्यं नास्ति चेत्, धिया रममाणकौशल्यं नास्ति चेत्, बुद्ध्या अवगत्य विश्लेषणादिकं विधाय अग्रे सर्तुम् अग्रे गन्तुं योजनादिकं कर्तुं न प्रभवति चेत् सः सर्वथा मृतप्रायः एव भवति। स्व उद्देशं स्वजीवनस्य उद्देशमपि पूर्णरूपेण अवाप्तुमेव न शक्नोति। अतः भक्ति यदे दुःखं सुखम् एतदुभयमपि समं यस्य सः समदुःखसुखः तं समदुःखसुखं धीरम् एते न व्यथयन्ति। मात्रास्पर्शाः एते द्वन्द्वादयः न व्यथयन्ति। सुखं दुःखं सुखं सुखवत् मन्यमानम् अमृतत्वसाधनाय स्ववर्णोचितं युद्धादिकर्म करोति। स्वकीयं कर्म वर्णोचितं कर्म, अर्जुनस्य वर्णोचितं कर्म युद्धं कर्म। अतः तत्कर्म कर्तव्यम्, अन्तपर्यन्तं गच्छेत् फले अभीप्सा न भवेत्। राज्यसुखलोभेन न कुर्यात्। यतोहि ते अर्जुनः एव पूर्वमकथयत्
यद् राज्य सुख लोभेन हन्तुं स्वजनमुद्यताः इति राज्य सुख लोभेन विद्यमानाः ते तादृश राज्य सुख लोभः स्वस्मिन् न स्यात् किन्नो राज्येन गोविन्दा किं भोगैर्जीवितेन वा इति भोग जीवितमुद्दिश्य यदि इदं युद्धं क्रियमाणं भवति तर्हि फलाभिसंधि सहितं तत्कर्म भवति अतः फले अभिसंधि ही मा भवेत् तदेव वक्ति स्पष्टयन्ति फलाभिसंधि रस अनभिसंहित फलं कर्म युद्धादिकं कर्म कुर्वाणं तदंतर्गताः शस्त्रपातादि मृदु क्रूरस्पर्शाः कर्मणि सुखदुःखादिकं शैत्यौष्ण्यादिकं सर्वं भवति मृदु कठोरस्पर्शादिकमपि भवति युद्धे कर्मणि मृदु कठोरस्पर्शादिकमेव कठोरस्पर्शादिकमेव आयुधादि संबंधेन कठोरस्पर्शादिकं शस्त्रपादादिना क्रूरस्पर्शादिकं रक्तशोणितादि निस्सरणं भवति परिपूर्णरूपेण मांसादिकं बहिरान आयान्ति शिरादिकं कर्तितं भवति एवं रूपेण क्रूरस्पर्शादिकं तु तादृशस्य कृते न व्यथयन्ति यः अनभिसंहितं अनभिसंहितफलं स्वकीयं कर्म कुरुते तत्कृते तु इदं अमृतत्वाय भवति अनेन तत्कृते क्लेशो न भवति इत्यर्थः व्यथा न भवति यं समदुःखसुखं न व्यथयन्ति यं धीरं न व्यथयन्ति सः अमृतत्वाय कल्पते हे अर्जुन त्वत्कृते एतादृशस्पर्शादिना व्यथा न भवेत् तदानीमेव त्वं अमृतकल्पो भवितुमर्हसि नाम अमृतयोग्यो मोक्षार्हो भवितुमर्हति इतः भवात् संसारात् पूर्णरूपेण मुक्तो भवितुमर्हसि न व्यथयन्ति अमृतत्वं सा न त्वादृशो सुखदुःखसहिष्णुः दुःख असहिष्णुः इत्यर्थः त्वन्तु दुःखम् असहमानः इदानीमत्र युद्धं न करोमि इति वक्ति युद्धं तु केन सह भवति शत्रुणा सहैव भवति शत्रुः योऽपि कोऽपि वा भवितुमर्हति यः शत्रुः तस्मिन् शत्रुत्वं निर्धार्य त्वदीयः यो धर्मः शास्त्रविहितः वर्तते सः तत्र आचरणीयः शीतोष्णभीत्या कर्मठाः ब्राह्मणाः गङ्गादिषु स्नानादिकमपि कर्तुम् अधीराः उपरिष्टादेव भवन्ति चेत् ते स्वीयं ब्राह्मण्यं धर्मदायित्वं निर्वोढुं किं शक्नुवन्ति न कथमपि शक्नुवन्ति न भवितुमेव अर्हति अतः तत्कृते स्पष्टरूपेण निगदति अतः आत्मना यद् न त्वादृशः दुःखस् असहिष्णुः त्वन्तु दुःखम् असहमानः एव इदानीमेवं वक्ति यतोहि उद्देशः बुद्धिः राज्यसुखे वर्तते यतोहि तान् राज्यसुखलोभिनं त्वं भावयति मत्कृते एतद् राज्यसुखं मास्तु इत्यपि कथयति निषेधमुखेन तु त्वयि अपि तत्र उद्देशः अन्तर्गर्भितः इति ज्ञायते अतः त्वम् इदानीं
अत्र दुःखम् असहमानः एव स्वकीयं युद्धरूपम् इदं क्षात्रं धर्मरूपं कर्म कर्तुं न उद्युक्तः अनिच्छन् वर्तसे। अतः तं वक्ति शरीरं तु अनित्यम् आत्मा तु नित्यः तद्विषये तु भवता चिन्तनीयमेव नास्ति चिन्तनीयमेव नास्ति त्वमिति चेत् अर्जुनः प्रत्यगात्मा अतः आत्मना नित्यत्वात् अत्र कर्तव्येतावत् अत्र कर्तव्यमित्यर्थः एतावत् स्ववर्णाश्रमोचितं कर्म त्वया कर्तव्यमेव करोति चेदेव अमृतत्वाय कल्पते। यं हि न व्यथयन्त्येत पुरुषं पुरुषऋषभा समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। यत्तु इति अग्रे नासतो विद्यते भावः इति मन्त्रः एषः श्लोकः एषः तत्र भाष्यमपि किञ्चित् दीर्घं पूर्णं न भवति अस्मिन् वर्गे अतः श्वः अग्रिमे वर्गे चालयामः।